योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्री गुरुभ्यो नमः। उपस्थितेभ्यः सर्वेभ्यः विद्वज्जनेभ्यः मम प्रणामाः। राधा माधव आदर्श संस्कृत महाविद्यालय पक्षतः योगसूत्राणां विषये व्याख्यानमाला प्रचलति। तस्मिन्नेव क्रमे अद्य वयं समाधिविषये किञ्चित् पठामः। ग्रन्थः कथम् अनुवृत्तः इति प्रथमम् अवधेयम्। अथ योगानुशासनम् इति योगस्य योगविषयकं शास्त्रम् आरभ्यते इति प्रतिज्ञा कृता। ततः अनन्तरं योगस्य लक्षणमुक्तं। योगः चित्तवृत्तिनिरोधः इति। ततः अनन्तरं यदा चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानम् इति च उक्तम्। एवं निरूप्य ततः अनन्तरं पञ्चवृत्तीनां विषये निरूपणं कृतं। वृत्तयः पञ्चदयः क्लिष्टाः क्लिष्टाः प्रमाणविपर्यय विकल्प निद्रा स्मृतयः इत्यादिभिः सूत्रैः वृत्तीनां विषये निरूपणं कृत्वा ततः परं वृत्तिनिरोध उपायम् आह भगवान् अभ्यासवैराग्याभ्यां तन्निरोधः इति। अभ्यासस्य विषये निरूपितं, वैराग्यस्य च विषये निरूपितं। यदा वैराग्यं निरूपितं तदा वैराग्यस्य द्विधा विभागः कृतः, परवैराग्यम् अपरवैराग्यम् इति। दृष्टेषु विषयेषु अदृष्टेषु च विषयेषु तृष्णाभावः अपरं वैराग्यम् इति निरूपितं। तदेव वशीकारसंज्ञा इति पदेन च कथितं। तत्र च सूत्रम् एवमस्ति, दृष्ट आनुश्रविक विषय वितृष्णस्य वशीकारसंज्ञा वैराग्यम् इति। ततः परं परवैराग्यं निरूपितं, तत्परं पुरुषख्यातेः गुणवैतृष्ण्यम् इति। ततः अनन्तरम् अभ्यासवैराग्यसम्पन्नस्य समाधिः जायते। समाधिः द्विविधः, एकः सम्प्रज्ञातसमाधिः, अपरः असम्प्रज्ञातसमाधिः। तत्र सम्प्रज्ञातसमाधेः विषये निरूपणं कृतं। वितर्क विचार आनन्द अस्मितारूपानुगमात् सम्प्रज्ञातः इति। तत्र सम्प्रज्ञातसमाधेः चातुर्विध्यं प्रदर्शितम्। इतः परम् असम्प्रज्ञातसमाधेः विषये पठनीयमस्ति। असम्प्रज्ञातसमाधिं सूत्रयति आचार्यः पतञ्जलिः। विराम प्रत्ययाभ्यासपूर्वः संस्कारशेषः अन्यः इति। पदस्य अर्थं दृष्ट्वा वयम् अग्रे गच्छामः। तत्र विरामः इति शब्दस्य विराम प्रत्ययाभ्यासपूर्वः इति सम्पूर्णम् एकं पदं। तत्र एकैकम् अंशं स्वीकृत्य अर्थं कथयामि पूर्वम्। विरामः इति शब्दस्य वृत्तीनाम् अभावः इति अर्थः। विरामः वृत्तीनाम् अभावः। अग्रे प्रत्ययः इति वर्तते। प्रत्ययः इत्यस्य कारणम् इति अर्थः। विरामः विरामस्य प्रत्ययः विराम प्रत्ययः। वृत्तीनां निरोधं प्रति कारणम् इति अर्थः। वृत्तीनां निरोधं प्रति, सर्वासां वृत्तीनां निरोधं प्रति किं कारणं? परवैराग्यं कारणं भवति। अतः विराम प्रत्ययः इति पदेन परवैराग्यम् इति अर्थः सिद्ध्यति। तस्य परवैराग्यस्य अभ्यासः पूर्वं यस्य समाधेः सः समाधिः विराम प्रत्ययाभ्यासपूर्वकः समाधिः भवति। अयम् अभिप्रायः वर्तते। परं वैराग्यं यस्य समाधेः साधनं भवति सः समाधिः असम्प्रज्ञातसमाधिः।
तत्परं पुरुषख्यातेः गुणवैतृष्ण्यम् इति सूत्रेण परं वैराग्यं निरूपितं। तादृशं परं वैराग्यम् असंप्रज्ञातसमाधेः साधनं भवति। तथा च विराम प्रत्ययाभ्यासपूर्वः इति अर्थः सिद्धः। अन्यः असंप्रज्ञातः संस्कारशेषः। संस्कारशेषः इत्यस्य कः अभिप्रायः? यदा असंप्रज्ञात समाधिः जायते तदानीं चित्ते संस्कारमात्रम् अवशिष्यते, संस्कारं विहाय अन्यत् किमपि नैव अवशिष्यते। अतः उच्यते संस्कारशेषः। अन्यः असंप्रज्ञात समाधिः विराम प्रत्ययाभ्यासपूर्वकः संस्कारशेषः। सूत्रार्थः सिद्धः। विराम प्रत्ययाभ्यासपूर्वः संस्कारशेषः अन्यः। अयं यः समाधिः वर्तते सः एव निर्बीजः समाधिः इति च कथ्यते। विराम प्रत्ययाभ्यास पूर्व संस्कार शेषोऽन्यः इति सूत्रस्य व्याख्यानं जातम्। इतः परम् असंप्रज्ञात समाधेः विभागं प्रदर्शयितुम् इच्छति भगवान् सूत्रकारः। प्राग संप्रज्ञात समाधेः विषये निरूपणं कृत्वा तस्य विभागाः अपि प्रदर्शिताः, वितर्कः विचारः इत्यादि रूपेण। इदानीम् असंप्रज्ञात समाधेः विभागं प्रदर्शयितुम् इच्छति। तत्र असंप्रज्ञात समाधिः द्विविधः। एकः भवप्रत्ययः इति, द्वितीयः उपायप्रत्ययः इति। तत्र भवप्रत्ययः यः वर्तते सः मुमुक्षु भिन्नस्य भवति। यः मोक्षं प्राप्तुम् इच्छति तस्य भवप्रत्ययः न, तस्य उपायप्रत्ययः भवति। भवप्रत्ययः कस्य भवति इति एतम् अर्थम् आह भगवान्। भवप्रत्ययः विदेह प्रकृतिलयानां। पुनः वदामि, असंप्रज्ञात समाधौ विभागद्वयं वर्तते। भवप्रत्ययः इति, अनन्तरम् उपायप्रत्ययः इति। भवप्रत्ययः मुमुक्षूणां कृते न, अन्येषां कृते। भवप्रत्ययं विहाय उपायप्रत्ययः मुमुक्षूणां कृते। भवप्रत्ययः कस्य कृते इति इमम् अंशम् अस्मिन् सूत्रे आह। भवप्रत्ययो विदेह प्रकृतिलयानाम् इति। तत्र विदेह प्रकृतिलयानां, विदेहे लयः येषां जातमस्ति तेषां कृते, प्रकृतौ लयः येषां जातमस्ति तेषां कृते भवप्रत्ययः इति असंप्रज्ञात समाधिः भवति इति सामान्यः अर्थः। तत्र विदेहलयः इत्यस्य कः अर्थः, प्रकृतिलयः इत्यस्य च कः अर्थः इति अवधेयं भवति। भूतम्, इन्द्रियम् इत्यादिः विकारः। अस्मिन् विकारे अनन्य भावनया देहपातात् अनन्तरं भूते अनन्य भावः अस्ति इति कृत्वा एव तत्र लयः जायते। पुनः वदामि, भूतानि इन्द्रियाणि च विकाराः। सः भूतानि इन्द्रियाणि च आत्मा न, परन्तु भूतेषु वा इन्द्रियेषु वा आत्मभावः कस्यचित् वर्तते। तादृशस्य पुरुषस्य देहपातात् अनन्तरं भूतात्मभाव प्राप्तिः अथवा इन्द्रियात्मभाव प्राप्तिः भवति। इदमेव विदेहलयः इति पदेन कथ्यते। तत्र एवं व्याख्याने लिखितमस्ति, भूतेन्द्रियाणाम् अन्यतमस्मिन् विकारे अनात्मनि आत्मभावनया देहपातानन्तरं भूतेन्द्रियेषु लीनाः विदेहाः। भूतेषु लीनाः वा भवन्ति अथवा इन्द्रियेषु वा लीनाः भवन्ति। एतादृशाः योगिनः उच्यन्ते विदेहलयाः इति। अग्रे तेषामपेक्षया केचन भिन्नाः भवन्ति। ते प्रकृतौ आत्मानं पश्यन्ति। तेषां प्रकृतौ लयः जायते, ते प्रकृतिलयाः इति कथ्यन्ते। तथा च
देहादिषु ये आत्मभावं पश्यन्ति तेषां देहपाताद् ऊर्ध्वं देहात्मभाव प्राप्तिः जायते ते विदेहाः इति कथ्यन्ते। ये तावत् प्रकृतौ आत्मभावं पश्यन्ति तेषां प्रकृतौ लयः भवति ते प्रकृतिलयाः इति कथ्यन्ते। येषां प्रकृतिलयः जातः भवति येषां च विदेहलयः जातः भवति तेषामपि चित्तवृत्तीनां निरोधः जायते। तेषु अपि काचिदपि चित्तवृत्तिः न भवति, संस्कारमात्रम् अवशिष्यते। अतः तेषाम् अपि असंप्रज्ञात समाधि स्थितिः अस्ति। तेषां या असंप्रज्ञात समाधिः अथवा यः असंप्रज्ञात समाधिः सः भवप्रत्ययः इति कथ्यते। भवः प्रत्ययः कारणं यस्य समाधेः सः समाधिः भवप्रत्ययः समाधिः इति अर्थः। तथा च सूत्रार्थः सिद्धः भवप्रत्ययः विदेह प्रकृतिलयानाम् इति। भवः इत्यस्यापि व्युत्पत्तिः प्रदर्श्यते। भवन्ति जायन्ते अस्यां जन्तवः इति अविद्या भवः इति शब्देन कथ्यते। अविद्या शब्दस्य कः अर्थः? अविद्या शब्दस्य अर्थं सूत्रकारः अग्रे वदिष्यति। अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुखात्मक ख्यातिः अविद्या इति। अनित्यादिषु देहेन्द्रियादिषु आत्मभावः अविद्या इति पश्चात् सूत्रकारः कथयिष्यति। तथा च इयम् अविद्या एव अत्र भवः इति पदेन कथितमस्ति। तथा च अनात्मनि आत्मबुद्धिं स्थापयति कश्चित् तस्य देहपाताद् ऊर्ध्वम् एकं तु विदेहलयः भवति, विदेहे लयः भवति अथवा प्रकृतौ लयः भवति। एवं यस्य लयः जायते सः विदेहः इति पदेन कथ्यते अथवा प्रकृतिलयः इति वा कथ्यते। प्रकृतौ लयः येषां ते प्रकृतिलयाः एवं व्याख्यानं कर्तव्यं। तथा च विदेह प्रकृतिलयानां भवप्रत्ययः इति असंप्रज्ञात समाधिः सिद्ध्यति। इतः परम् उपाय प्रत्ययः असंप्रज्ञात समाधिः केषां भवति इति कथ्यते। श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वकम् इतरेषां योगिनां मुमुक्षूणाम् उपाय प्रत्ययः असंप्रज्ञातः समाधिः कथं भवति? एतद् श्रद्धादिपूर्वकं यद् श्रद्धादिकम् उक्तं तत्पूर्वकं भवति। श्रद्धा इत्यस्य कः अर्थः? पुरुषगोचरा सात्विकी श्रद्धा। पुरुषविषयिणी सात्विकी या वर्तते सा श्रद्धा। तया श्रद्धया वीर्यं जायते। वीर्यं नाम प्रयत्नः। ततः अनन्तरं वीर्यं जायते इति उक्तं खलु। वीर्यात् पश्चात् यमादीनाम् अनुष्ठानं करोति। यमादीनाम् अनुष्ठानात् अनन्तरं स्मृतिः इति पदेन इह ध्यानं विवक्षितं तद्भवति। ततः अनन्तरं समाधिः, संप्रज्ञात समाधिः इत्यर्थः। समाधिः तेन च प्रज्ञा जायते, पुरुषविषयिणी प्रज्ञा जायते। एवं यदा प्रज्ञा जायते तदानीम् अस्य योगिनः असंप्रज्ञात समाधिः भवति। इदमेव मनसि स्थापयित्वा आह भगवान् सूत्रकारः श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वकम् इतरेषां योगिनाम् असंप्रज्ञातः समाधिः उपाय प्रत्ययः असंप्रज्ञात समाधिः श्रद्धा वीर्य स्मृति समाधि पूर्वकः भवति इति अन्ततो गत्वा सूत्रार्थः सिद्ध्यति। इतः परं तत्र असंप्रज्ञात समाधि प्राप्तौ साधने कश्चन विशेषः वक्तव्यः। सः विशेषः श्वः निरूप्यते। एतावन्तं विषयं निरूप्य अहं विरमामि। धन्यवादाः।